तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः
तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी
परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैः बन्दीकृतमिव नवीनार्ककिरणम्।